ॐ श्री परमात्मने नमः। अथ विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः सान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्वन्तः कमर्चन्तः प्राप्नुयोर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं त्वन्नाम सहस्रेण उरुधः शत्रुत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्स्त्वन्नमस्यस्य यजमानस्तनमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता ततः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणुपापभयापहम् यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुरषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सर्वादिरच्युतः वृषाकपरिमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुर्वरारोः महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः राजश्रुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः सुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियः महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः
मारीचिर्धर्मणो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः मृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनोद्वृत्तात्मा संवृतः संप्रमर्दनः संवर्तको वह्निर्निलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जहर्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा बृहोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिविष्टः प्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः सिद्धस्वष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभो युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदन्तजित् इष्टो विष्टः शिष्येष्टः शिखण्डी नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वा सवानुजः अपां निधिरधिष्ठनम् अप्रमतः प्रतिष्ठतः स्कन्दः स्कन्धरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरहृत् महारिद्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः सम्यज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः इक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परिऋद्धे परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठापुरः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुद्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विश्वस्तारस्तवरस्थाणुः प्रमाणं बीजमव्ययम् आर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्भिडहस्तविष्टो भूर्धर्मयूपो महात्मकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञो महेज्यश्च कर्तुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः स्वप्नः स्वावसो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मे सदसतक्षरमक्षरम् अविज्ञाता सहस्रांसुरविधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतविद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमको मृतपाः सोमः रुजित्पुरुषोत्तमः विनयोजयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षे मुकुन्दो विक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्यः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिदशदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेढः कान्दगी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः
वेदासाङ्गोजितः कृष्णो दृढाशङ्कर षडोक्षितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः षष्ठुर्गतिसप्तमः विदर्वाखण्डपरशुरदारुणो द्रवणप्रदा दिविस्पृक सर्वदृग्व्यासो वाचस्पतिरयोनिजः कृशामासामगः श्यामा निर्वाणं भेषजं विशत सन्न्यासकृक्षमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गशान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोगतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्तः क्षेमकृक्षवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधा श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकराश्रयः श्रीमाल्लकोत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिक्षिन्नसंशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धोर्प्रतिरथः कुदुम्नोमितविक्रमः कालनेमिनिः वीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवात् केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः निर्देशे वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्राह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्राह्माज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्ञो महायज्ञो महाहविः स्तभ्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पूर्णकीर्तिर्नामयः मनोज्वस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमराहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवा सर्वासुनलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवहकः किं यत्तत्पदनमुत्तमं लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गशन्नन्दगी वीरः विषमः शून्यो धृतशीरचलश्चलः आमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सत्यमेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतांवरः व्यग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकशारङ्गः सुतन्तुस्तं तुवर्धनः इन्द्रकर्मा महाकर्मा कृत्कर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः प्रजन्यः पावनो नीलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः शुद्धः शत्रुजिक्षत्रुतापनः न्यग्रोधोदुम्बरो स्वभ्यश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्यः सप्रेधा सप्तमाहनः अमूर्तिर्नघोचिन्त्यो भयकृद्भयनाशनः अडुर्बृहत्कृशः स्थूलो गुडभृत्रिगुणो महान् अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः स्वर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदयमितादमः दण्डोदमयितादमः अपराजिता सर्वशः नियन्ता नियमो यमः सत्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियोः प्रियकृत्कीर्तिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः निर्विणः सुधामर्षि लोकाधिष्ठानमद्भुता सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिगृस्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्री विक्रमर्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विदित्तमो वीतभयः
पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्नाशनः वीरः रक्षणहस्तं तो जीवना पर्यवस्थितः अनन्तरूपो नन्दश्री जितवन्यो भयापः चतुरस्रो गभीरात्मा विदुषो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादिर्भीमो भीमपराक्रमः नादारनिलयो दाता पुष्पहासा प्रजाकरा ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पडः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पडः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युर्जरातिगः भूर्भुवः स्वस्तरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञानकृद् यज्ञगुह्यामन्नाद एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकीनन्दनः स्रष्टा क्षितीशा पापनाशनः शङ्खभृङ्नन्दगी चक्री शारङ्गधनवा गदाधरः रताङ्गपाणिरक्षोभ्य सर्वप्रहरायुध ॐ नमैते।